राजस्य नमः, तं तमस्य नमः, आत्मने नमः, परमात्मने नमः, विज्ञानात्मने नमः, श्रीगुरुभ्यो नमः, परमगुरुभ्यो नमः, परमेष्ठगुरुभ्यो नमः, सर्पभूषणाय नमः, भस्मविल्पनाय नमः, डम्बरोष्टाय नमः, महादेवाय नमः, विनायकस्ताय नमः। प्रथमे च महादेव, द्वितीयं च महेश्वर, तृतीये शङ्कर नाम, चतुर्थे वृषभध्वज, पञ्चमे बुद्धिवासं च, षष्ठकामान् धरासनं, सप्तमे देवेदेवेश, नीलकण्ठ मदाष्टमे, नवमेश्वरो नामं, दशम पार्वती प्रिय, रुद्र एकादश नामं, द्वादश श्रीमुच्यते। ॐ त्र्यम्बकं सुगन्धि पुष्पवर्धनं बारुकमे वन्दना मृत्युमुख नमः शिवाय महारुद्राय भगवतो आखण्डेश्वराय साहित्य समर सुस्थन आयसन नमः। यशवाद्यं आखण्डेश्वराय नमः, यशारिकं आखण्डेश्वराय नमः, यशगन्धं आखण्डेश्वराय नमः, यशपुष्प आखण्डेश्वराय नमः। एक।